येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं संख्यायाः संवत्सरसंख्यस्य च इति सूत्रं वयं ह्यः आरब्धवन्तः। परन्तु समयाभावेन तत्र पूर्णविवरणं न जातं, ततः वयम् अद्य आरब्धं 1752। संख्यायाः संवत्सरसंख्यस्य च इति तत्र अस्ति। संख्यायाः उत्तरपदस्य वृद्धिः स्यात् निदादौ प्रत्यये परे इति एकः। तत्र संख्यावाचकशब्दात् संवत्सरशब्दे परे तादृशं पदं प्रातिपदिकं। तदनन्तरं संख्यावाचकशब्दः, ततः पुनः संख्यावाचकशब्दः, तादृश प्रातिपदिकं समासिकप्रातिपदिकं। तर्हि समस्तप्रातिपदिकं भवति तत्र तादृश स्थानद्वयं। ततः नितादौ प्रत्यये उत्तरपदस्य वृद्धिः स्यात् इति उक्तं। संख्यायाः उत्तरपदस्य वृद्धिः स्यात्। संख्या उत्तरपदं किं स्यात्? एकं तु संवत्सरम् इति स्यात्, अन्यथा किं स्यात्? संख्यावाचकशब्दः स्यात्। यदि एवं भवति चेत् निदादौ प्रत्यये परे उत्तरपदस्य वृद्धिः स्यात् इत्यर्थः। स्पष्टमस्ति। तत्र द्विसंवत्सर इति शब्दः, द्विसंवत्सर इति शब्दः द्विसंवत्सर इति शब्दे किं भवति? द्वयोः संवत्सरयोः भृतः अधीष्ट भृत भूत इत्यादि अर्थे भवति। तर्हि द्वयोः संवत्सरयोः भृतः इत्यर्थे द्विसंवत्सरशब्दात् ठञ्प्रत्ययः भवति। ठञ्प्रत्ययः भवति चेत् ठञ्प्रत्यये सति तत्र किं भवति? द्विसांवत्सरिकः उत्तरपदस्य अनेन सूत्रेण उत्तरपदस्य वृद्धिः भवति। तर्हि द्विसांवत्सरिक इति रूपं भवति ठञ्प्रत्ययस्य इकादेशः इत्यादि। एवमेव तत्र संख्यावाचकशब्दात् संवत्सरशब्दः परे अस्ति। अपरम् उदाहरणमस्ति द्वे षष्ठी भृतः द्विषाष्टिकः इति। तत्र द्विषष्टिशब्दः, द्विषष्टिशब्देपि एवमेवमस्ति। द्वि इति संख्या, तदुत्तरं पुनः संख्यावाचकशब्दः। तर्हि एवं द्विषष्टि इति शब्दः। द्विषष्टि इति शब्दात् ठञ्प्रत्ययः भवति, नित् अस्ति, इक आदेशः। अनेन सूत्रेण उत्तरपदवृद्धिः भवति। उत्तरपदवृद्धिः भवति चेत् द्विषाष्टिक इति रूपं भवति। द्विषाष्टिक इति रूपं भवति। एवं तत्र रूपद्वयं तत्र अस्मिन् उदाहरणे दत्तमस्ति। तत्र एकं विवरणं करोति। संख्यायाः परिमाणान्तस्य इति सूत्रं तु पूर्वमेव उक्तमस्ति खलु। संवत्सरः अपि एकया दृष्ट्या परिमाणमस्ति खलु। द्वादशानां मासानां परिमाणमस्ति खलु एकसंवत्सरः इत्युक्ते। संवत्सरः अपि एकया दृष्ट्या परिमाणः अस्ति। तर्हि परिमाणग्रहणेनैव संवत्सरग्रहणे सति पुनः विशेषतया अत्र संवत्सरस्य ग्रहणं किमर्थम् इति प्रश्नः। संख्यायाः परिमाणान्तस्य कारणं परिमाणात्मकमस्ति संवत्सरः इति। द्वादश मासानां समष्टिसूचकमस्ति संवत्सरः इति। तर्हि अतः प्रकृतसूत्रेण संवत्सरग्रहणस्य आवश्यकता न दृश्यते। परिमाणान्तस्य
असप्ज्ञाशाणयोः इति सूत्रेणापि एतत् कार्यं भवितुमर्हति। तथापि तत्रापि सूत्रमस्ति, परिमाणान्तस्य असप्ज्ञाशाणयोः इति सूत्रमपि अस्ति परिमाणान्तस्य, तेन भवति। तर्हि तेन भवति चेत् पुनः अस्मिन् सूत्रे किमर्थं विशेषतया परिमाणग्रहणं, तस्य का चरितार्थता इति पृष्टे सति तत्र वदति तद् संवत्सरग्रहणं परिमाणग्रहणे कालपरिमाणस्य अग्रहणार्थम् इति। अन्यत्र कुत्रापि परिमाणग्रहणेन कालपरिमाणस्य ग्रहणं न भवति इति। तेन कारणेन कालपरिमाणग्रहणं विशेषतया दत्तवान् आचार्यः संवत्सर इति। तस्य आशयः अन्यत्र कुत्रापि परिमाणशब्देन कालपरिमाणस्य ग्रहणं नास्ति इति दर्शयितुं संवत्सरशब्दस्य विशेषप्रयोगः कृतः। कालपरिमाणः यदि परिमाणशब्देन गृह्यते तर्हि अत्र संवत्सरशब्दस्य पुनः ग्रहणस्य आवश्यकता नास्ति। तर्हि आचार्यस्य प्रवृत्तिः किं ज्ञापयति? आचार्यः यत्र परिमाणशब्दस्य प्रयोगः कृतः तत्र परिमाणघटकेषु कालः न अन्तर्भूतः इत्यर्थः। तेन कारणेन आचार्यः अत्र संवत्सरशब्दस्य विशेषग्रहणं कृतम् इति अस्माभिः ज्ञातव्यम्। तदेव तत्र उक्तं, पश्यतु, संख्यायाः परिमाणान्तस्य इत्येव सिद्धे संवत्सरग्रहणं परिमाणग्रहणे कालपरिमाणग्रहणार्थम् इति उक्तम्। तत्र तेन द्वैमासिकः इति उत्तरपदवृद्धिः न भवति। तत्र पश्यतु, तत्र द्वैमासिक इति शब्दः अस्ति। द्वैमासिक इति द्वैसमिकः इति वर्षार्थः। द्वैसमिक इति शब्दः अस्ति। द्वैसमिक इति शब्दे किमर्थम् उत्तरपदस्य वृद्धिः नास्ति? सम इति वर्षपर्यायवाचकः शब्दः कालपरिमाणमस्ति, परिमाणवाचकः शब्दः अस्ति, कालः अस्ति तत्र। तेन कारणेन अत्र द्वैसमिक इति शब्दे तत्र उत्तरपदवृद्धिः नास्ति। यदि परिमाणग्रहणेन सर्वेषां परिमाणानामिव कालपरिमाणस्यापि ग्रहणं भवति स्म तर्हि द्वैसामिक इति रूपं भवति स्म, द्विसामिक इति रूपं भवति स्म। तर्हि तेन कारणेन अत्र तथा नास्ति। द्वैसामिक इति उत्तरपदवृद्धिः न भवति। किमर्थं? तत्र द्वैसमिक इत्यत्र द्वि इति संख्याशब्दः अस्ति, परन्तु तदनन्तरं संवत्सरशब्दः वा अथवा संख्यावाचकशब्दो वा नास्ति। तेन कारणेन तत्र किं न भवति? उत्तरपदवृद्धिः न भवति। कालपरिमाणं तु अत्र न गृह्यते। एवम् उक्त्वा वयम् अग्रे गच्छामः। वर्षाद् लुक् च, वर्षाद् लुक् च, वर्षात् लुक् च इति त्रिपदं सूत्रम्। वर्षात् लुक् च इति त्रिपदं सूत्रम्। दिगोः वा इति अत्र अनुवर्तते। दिगोः वा इति अनुवर्तते। प्रकरणं तु एतदेव अस्ति, पञ्चमाध्यायस्य प्रथमपादे 88तमं सूत्रम्। तमधीष्टो भृतो भूतो भावी इत्यपि अनुवर्तते। तर्हि द्विगोः वा अनन्तरं किं किमस्ति? तमधीष्टो भृतो भूतो भवी तथित इति तदपि अनुवर्तते। तयोः द्वयोः अनुवर्तनेन सह अन्य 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 अधिकारसूत्राणि अपि तत्र भवन्ति। तत्र एवमस्ति, वर्षशब्दान्तात् द्विगोः वा खः इति अस्ति। वर्षशब्दान्तात् द्विगोः, द्विगुसमासः। पूर्वशब्दः संख्यावाची भवेत् द्विगुसमासे। उत्तरशब्दः, उत्तरपदं वर्षशब्दः भवति। वर्षशब्दान्तात् इति, वर्षशब्दान्तात् द्विगोः विकल्पेन ख प्रत्ययः भवति। विकल्पेन ख प्रत्ययः भवति। पक्षे ठञ् अनन्तरं विकल्पेन लुक्। यदि लुक् अपि भवति अत्र, ठञ् अपि भवति, ख प्रत्ययोऽपि भवति इति तत्र त्रिधा रूपाणि भवन्ति, त्रीणि रूपाणि भवन्ति इति।
वर्षशब्दान्तात् द्विगोः वा खः स्यात् विकल्पेन ख प्रत्ययः स्यात् पाक्षिकरूपेण ठञ् प्रत्ययः स्यात् पुनः विकल्पेन तत्र लुक् प्रत्ययः लुक् लोपः अपि स्यात्। एवं त्रीणि रूपाणि एतस्य भवति। तर्हि तत्र तावदेव तस्य वक्तव्यं, तद्बहु तत्र किमपि अधिकं वक्तव्यं किमपि नास्ति। तत्र रूपाणि सन्ति द्विवर्षीणो व्याधिः, द्विवर्षीणो व्याधिः, द्विवर्षीणो व्याधिः इति उदाहरणं। द्विवर्षशब्दः, द्विवर्षशब्दः प्रथमं द्विवर्षशब्दात् खप् प्रत्ययः भवति इति चिन्तयतु। तर्हि ईन इति आदेशः भवति, द्विवर्षीणः इति रूपं भवति। खप् प्रत्यये, खप् प्रत्ययस्य ईन आदेशः, ईनादेशे द्विवर्ष ईन द्विवर्षीण इति भवति, नकारस्य नत्वं भवति। ठञ् प्रत्ययः भवति चेत् द्विवार्षिकः, ठञ् प्रत्ययः भवति द्वैवार्षिकः इति भवति खलु। उत्तरपदवृत्ति, रैट् रैट्, उत्तरपदवृत्ति। ठञ् प्रत्ययः भवति चेत् द्विवर्ष ठञ्जैक, तत्र अपवादरूपेण उत्तरपदवृद्धिः भवति, रैट्, पूर्वमुक्तमस्माभिः संख्यायाः। तदनन्तरं पुनः किं भवति, द्विवार्षिकः इत्यत्र उत्तरपदस्य वृद्धिः भवति इति तदग्रे अग्रे वदति, अग्रे अपि अस्ति, अग्रिमसूत्रं तदेव वदति। पश्यतु, वर्षस्य अभविष्यति इति सूत्रमस्ति, तस्मिन् विषये अग्रे अग्रे वदति। अस्तु, लुक् लोपः भवति चेत् किं भवति? लुक् लोपः भवति चेत् द्विवर्षः इति रूपं भवति। यः कोऽपि वा प्रत्ययः भवतु, द्विवर्षशब्दात् तस्य लुक् लोपः भवति, न ठञ् प्रत्ययम् इति स्वीकरोतु, अथवा कोऽपि वा ठञ् प्रत्ययम् इति स्वीकरोतु। तर्हि द्विवर्षशब्दात् ठञ् प्रत्यये सति अनेन सूत्रेण तस्य लुक् लोपः भवति, तर्हि द्विवर्ष इति अवशिष्यते। तस्मात् सुप्रत्ययरुक्ते विसर्गे द्विवर्षः इति रूपं भवति। एवं द्विवर्षीणः, द्विवार्षिकः, द्विवर्षः इति रूपत्रयं भवति, त्रीणि रूपाणि इति तत्र उक्तम्। अग्रिमं सूत्रं वर्षस्य अभविष्यति इति सूत्रम्। वर्षस्य अभविष्यति इति तत्र अग्रिमं सूत्रम्। शब्दद्वयं वर्षस्य अभविष्यति इति संख्यायाः उत्तरपदस्य किति तद्धिते सप्तमाध्यायस्य सूत्रम्। अत्र एतत् मिक्स् अस्ति, किञ्चित् कुत्रचित् अधिकतया सप्तमाध्यायस्य सूत्राणि अपि भवन्ति, कारणम् उत्तरपदवृद्धिः यत्र यत्र भवति तत्र सप्तमाध्यायस्य उत्तरपदाधिकारः भवति खलु, तत्र उत्तरपदाधिकारः भवति। तत्र उत्तरपदस्य अधिकारः किति तद्धिते च इति भवति। प्रासङ्गिकं सूत्रमत्र उत्तरपदस्य वृद्धिः स्यात् इति सूत्रार्थः। उत्तरपदस्य वृद्धिः स्यात्, कस्मिन् सन्दर्भे उत्तरपदस्य वृद्धिः स्यात्? तत्र उक्तम् अभविष्यति, अभविष्यति इति उक्तम्। तत्र एवमस्ति, संख्यावाची शब्दः, तस्मात् संख्यावाची शब्दात् उत्तरवर्ती वर्षशब्दः वर्षशब्दस्य अथवा तदुत्तरपदमस्ति, तस्य वृद्धिः आदिवृद्धिः स्यात् नित् नित् पित् प्रत्यये परे। यदि तत्र नियमः अस्ति, यदि तत्र तद्धितप्रत्ययः भविष्यदर्थे नास्ति चेत्, कारणम् अस्माकं तत्र चतुर्षु अर्थे पञ्चसु अर्थेषु भवति खलु, पञ्चसु अर्थेषु तत्र प्रत्ययः भवति। निर्वृत्तं, निर्वृत्तम्, अनन्तरम् अधीष्ट,
पुनः किमस्ति भृत भूत भवि भावि तर्हि भविष्यदर्थः यत्र नास्ति तत्र भविष्यदर्थः यत्र नास्ति तत्र उत्तरपदवृद्धिः भवति अर्थात् द्विगुसमासः संख्या उत्तरपूर्वपदम् उत्तरपदस्य वर्ष इति उत्तरपदम् अभविष्यदर्थः न भविष्यति इति अभविष्यत् इत्युक्ते न भविष्यति इत्युक्ते भाविनि अर्थे नास्ति चेत् अभाविनि अर्थे किं भवति उत्तरपदस्य वृद्धिः भवति तत्र द्विवार्षिकः इति रूपं भवति पश्यतु उत्तरपदस्य वृद्धिः जाता द्विवार्षिकः इति द्विवर्षशब्दात् अभविष्यदर्थे द्विवार्षिकः इति अत्र भूतकालार्थः वा तत्र किमपि तथा स्वीकरणीयं तत्र भविष्यदर्थं त्यक्त्वा स्वीकरणीयं तर्हि द्विवार्षिकः इति रूपं भवति इत्युक्ते भविष्यति इति त्यक्त्वा अन्येषु चतुर्षु अर्थेषु किं भवति उत्तरपदवृद्धि भवति इति अवगन्तव्यम् आहत्य पञ्च अर्थाः निर्वृत्तम् अधीष्ट भृत भूत भावि इति एवं पञ्च अर्थेषु भावि इति अर्थं विहाय अन्येषु चतुर्षु अर्थेषु किं भवति उत्तरपदस्य वृद्धिः भवति इत्यर्थः भविष्यत्यर्थे तु द्वैवार्षिकः इति रूपं भवति भविष्यत्यर्थे तु किं भवति द्वैवार्षिकः इति रूपं भवति तत्र तु उत्तरपदवृद्धिः नास्ति पूर्वपदस्य वृद्धिः भवति तद्धिदेषु अचामादेः इति भवति तद्धिदेषु अचामादेः इति आदिवृद्धिः भवति द्वैवार्षिकः इति रूपं भवति कारणं तस्य वैशिष्ट्यं नाम तत्र भविष्यदर्थः भवति तर्हि तत्र कश्चन प्रश्नः तत्र अधीष्ट इत्यपि अस्ति भृत इत्यपि अस्ति उभयत्रापि भविष्यदर्थस्य प्रतीतिः तु अस्ति है न भविष्यदर्थे अस्ति खलु तत्रापि भृत इत्यर्थः वा भवतु अथवा अधीष्ट इति अर्थः वा भवतु यदा कोऽपि उद्योगार्थम् आगच्छति भृति अड्वान्स् न ददाति भविष्यत्काले ददाति तत् एवं अधीष्ट शब्देपि अस्ति गत्वा प्रार्थनां करोति तर्हि पाठयतु इति तदपि भविष्यति काले अस्ति तर्हि एतयोः द्वयोः किमर्थम् एतयोः द्वयोः अपि तत्र भविष्यकालस्य प्रतीतिः तु अस्ति भविष्यदर्थस्य प्रतीतिः तु अत्र दृश्यते तर्हि तत्र सत्कारपूर्वककार्यमस्ति अधीष्ट इति वेतनादिकं दत्त्वा कार्यं कारयति इति अस्ति तद् उभयमपि कालान्तरे भवति उभयमपि सत्वरं न भवति कालान्तरे भवति तेन कारणेन अत्रापि वस्तुतः अभविष्यति इति प्रतिषेधः अत्रापि भवितुमर्हति अधीष्टार्थे अनन्तरं भृतार्थे च तर्हि उत्तररूपेण तस्य उत्तररूपेण अत्र वदति अधीष्ट भृतयोः अभविष्यति इति प्रतिषेधो न तत्र तथा प्रतिषेधो न अस्य विषये तत्र प्रतिषेधः नास्ति इति तत्र आचार्यः वदति तत्र किमर्थं नास्ति इत्युक्ते अधीष्ट तथा भृत इत्यत्र उभयत्रापि भूतार्थक क्तप्रत्ययः तत्र अस्ति इति वदति भूतार्थक क्तप्रत्ययः भूतशब्दः अपि भूतादोः क्तप्रत्ययः भवति तत्र भूत इति शब्दः अनन्तरम् अधीष्ट इत्यत्रापि क्तप्रत्ययान्तः शब्दः अस्ति तर्हि भूतार्थे क्तप्रत्ययः अस्ति इति कारणेन तत्र शब्दशक्तिः प्रतीतिः अस्ति भविष्यकालस्य परन्तु शब्दशक्तिः भृत इत्यत्र क्षम्यतां भूत इति अहम् उक्तवान् भृत अनन्तरम् अधीष्ट यदा उभयत्रापि भृत अधीष्ट उभयत्रापि तत्प्रत्ययकारणेन भूतकालस्य शब्दशक्तिः अस्ति कारण उभयत्रापि भूतकालस्य कृतप्रत्ययस्य प्रयोगः कृतः अस्ति गम्यते हि तत्र भविष्यत्ता परं न तु तद्धितार्थः तत्र तद्धितार्थः तथा नास्ति गम्यते हि तत्र भविष्यत्ता गम्यते परन्तु तथा नास्ति
तद्धितप्रत्ययेन भूतकालविशिष्ट अध्येषणम् एवं भरणकर्मकरूपं कार्यं भवति तत्र कार्यं। तर्हि सत्कारः अत्र अस्ति, भरणपोषणादिकं यदा यदा भृत इति तस्य आशयः सः अस्ति। यदा कार्यं करिष्यति इति अस्ति, तथापि तत्र तद्धितार्थः सः नास्ति इति। तद्धितार्थः तु तत्र भृत अनन्तरम् अधीष्ट इति द्वयमस्ति इति कृत्वा गम्यते हि तत्र भविष्यता। तत्र भविष्यदर्थः गम्यते। एवं तत्र किं भवति, प्रतिभाति एवं, परन्तु तथा नास्ति, न तु तद्धितार्थः इति आचार्यः तत्र उक्त्वा तत्र नास्ति एषः विषयः इति उक्त्वा अग्रे गच्छति। द्वे वर्षे अधीष्टो भृतो वा कर्म करिष्यति इति द्विवार्षिको मनुष्यः। परिमाणान्तस्य असप्ज्ञाशाणयोः भिन्नं वार्तिकं। तत्र पश्यतु, द्वे वर्षे अधीष्टो भृतो वा कर्म करिष्यति इति द्विवार्षिको मनुष्यः इति। तत्र तस्य एवम् उदाहरणं दत्तं तत्र अधीष्टः भृतः इति भूतकाले अस्ति। तेन कारणेन तत्र किं नास्ति, एवमस्ति, किञ्चिदेवं पश्यामः। मनोरमायां किञ्चित् इतोपि विवरणमस्ति। मनोरमाकारः तत्र वदति, अधीष्टभूत तत्र किञ्चित् पूर्वं पश्यतु, ननु एवं सति, निमेषः, अत्र इतः आरम्भः। ननु एवं सति द्वे वर्षे अधीष्टः भृतो वा कर्म करिष्यति द्विवार्षिक इत्यत्र कथम् उत्तरपदवृद्धिः इति प्रश्नः। तस्य विवरणं कृतं मया। भविष्यत्वस्य प्रतीतिः इत्याशङ्क्य आह अधीष्टभृतयोः अभविष्यति इति प्रतिषेधो न इति। कुत इत्याह गम्यते हि तत्र भविष्यता। तदपि मया उक्तम्। अध्येषण इति अधीष्ट इति भरणयोः तप्रत्ययेन भूतत्वमेव शब्दशक्त्या गम्यते। एतदपि उक्तं। शब्दशक्त्या भूतकालत्वमेव तत्र गम्यते, तदपि उक्तं। तद्धितप्रत्ययेन च तथाविध अध्येषण भरणकर्मीभूतौ प्रतीयेत। अर्थात् तत्र कर्मीभूतौ प्रतीयेत इति उक्तं। तद्धितप्रत्ययेन तथाविध अध्येषण भरण भृतः इति भूतकालार्थः एव तत्र प्रतीयेत इति। वर्षद्वयेन वेतनेन नियुक्तः इत्युक्ते भूतकालः एव तत्र प्रतीयेत, कारणं तस्य नियुक्तिः अभवत्, भृतः सः। अधीष्टः इत्यत्रापि सत्कारपूर्वकः व्यवहारः तु जातः अस्ति, स भूतकालः जातः। तत्र अधीष्ट इति वा भृत इति वा भूतकालप्रयोगे एव अस्ति। भूतत्वमेव शब्दशक्त्या गम्यते। तद्धितप्रत्ययेन च तथाविध अध्येषण भरण कर्मीभूतो प्रतीयेत। एवंविध अध्येषण भरणशिष्टयोस्तु भविष्यता कर्माचरणेन सम्बन्धः कर्म करिष्यति इत्यनेन अवगत इति न स तद्धितार्थः। तथा तद्धितार्थः नास्ति। एवं च तत्रापि भविष्यदर्थक तद्धितपरत्वाभावात् तत्र स्यादेव उत्तरपदवृद्धिः इत्यर्थः। तत्र उत्तरपदवृद्धिनिमित्तं कापि बाधा नास्ति। चित्तवति नित्यम् इति वक्ष्यमाणस्तु नित्यलुक् न भवति। एतस्मिन् विषये अहं तथा चित्तवति लुक् इति सूत्रं यदा आगच्छति, नित्यवति नित्यं, तदा तस्मिन् विषये वयं पश्यामः। एतद् तत्र एकं परिमाणान्तस्य असप्ज्ञाशाणयोः इति तत्र सूत्रानुसारं तत्र द्वौ कुडवौ प्रयोजनम् अस्य इति
द्वौ कौडविकः इति पूर्वमुक्तं सूत्रं परिमाणान्तस्य असज्ञाशाणयोः। अत्र कुडव इति परिमाणान्तशब्दः, तत्र उत्तरपदवृद्धिप्रसङ्गः चलति, उत्तरपदप्रसङ्गः चलति इति कृत्वा एतद् उदाहरणमपि अत्र दत्तं। किमस्ति? द्वौ कुडवौ प्रयोजनम् अस्य इत्यर्थे द्वौ कुडवौ प्रयोजनं परिमाणम् अस्य इत्यर्थे प्रयोजनम् अस्य इत्यर्थे उत्तरपदवृद्धि द्विकुडवशब्दाद् ठञ् प्रत्यये उत्तरपदवृद्धौ किं भवति? द्विकौडविकः इति रूपं भवति। द्विकौडविकः द्विकुडवशब्दः संज्ञापरिमाणान्त अशब्दाशाणयोः इति तत्र एतदनुसारं तस्य उदाहरणमस्ति एतत्। अत्र प्रसङ्गवशात् उत्तरपदवृद्धिप्रसङ्गवशात् तं स्मारयति आचार्यः अत्र। एवमेवं द्वाभ्यां सुवर्णाभ्यां क्रीतम् इत्यर्थे द्विसौवर्णिकम् इति उत्तरप्रतिपत्ति। तृतीयं तु किमस्ति? द्वाभ्यां निष्काभ्यां क्रीतम् इत्यर्थे द्विनैष्किकम्। एतत् सर्वं पूर्वम् अस्माभिः पठितमस्ति, आगतमस्ति। तेन कारणेन अहम् अत्र विवरणं न करोमि, अग्रे गच्छामि। एतत् सर्वम् अस्माभिः पूर्वं निष्कादिभ्यश्च इत्यादिकं वयं पठितवन्तः तत्र अग्रे तस्मिन् सन्दर्भे। असंज्ञा इति किम्? अत्र परिमाणान्तस्य असंज्ञाशाणयोः इति सूत्रे एतदपि तत्र आगतं। पञ्चकपालाः परिमाणम् अस्य इति पाञ्चकपालिकं तद्धितान्तः किमर्थम् इति संज्ञाद्वैषाणं कुलिजशब्दस्यापि उदाहरणमस्ति। तत्रापि सूत्रमस्ति। कुलिजशब्दमपि केचित् पठन्ति द्वैकुलिजिकः इति। एतदपि आगतम्, एतदपि मया प्रतिपादितं। भवन्तः पूर्वसूत्राणि पश्यन्तु। अग्रिमं सूत्रं चित्तवति नित्यम् इति अग्रिमं सूत्रं। चित्तवति नित्यम्। नित्यं लुक् विधायकं सूत्रम्। पुनरपि तत्र पञ्चमाध्याये वयं प्रविष्टाः। पञ्चमाध्यायस्य प्रथमपादस्य 980तमं सूत्रम्। एतस्मिन् अध्याये अपि अस्माकं शतसूत्रपर्यन्तं जायमानं दृश्यते इदानीं। कस्मिन् प्रकरणे? पञ्चमाध्यायस्य प्रथमपादे। एतदेक यदा भागवतसप्ताह इव वैयाकरणसिद्धान्तकौमुदी सांवत्सरिको यज्ञः चलति इदानीं। सांवत्सरिकः यज्ञः आदिवृद्धिः भवति। सांवत्सरिकः इति ठञ्प्रत्ययः। संवत्सरे निवृत्तम् इत्यर्थे सांवत्सरिकः कार्यक्रमः। अहम् इदानीं गतदिने यः सिम्रन्तया सह वार्तां कुर्वन् आसम्, अहं पश्यामि एतावत्पर्यन्तं मार्च मासस्य 26 दिनाङ्कतः आरब्धः यज्ञः एषः। यदा प्रथम लाक्डौन् पीरियड् आरभ्य एतावत्पर्यन्तं 1300 अहम् इदानीं पर्यन्तम् उक्तवान् अस्मि उपविश्य। आल्मोस्ट् 1300 सूत्राणि मया इदानीं पर्यन्तं प्रतिदिनं पाठयन् अस्मि। एतद् वस्तुतः मम 55 वर्षेषु कदापि जीवने न जातं कार्यम्। तर्हि अपकाराय भवति वा कोरोना, उपकाराय भवति वा इति मम इदानीं संशयः। मम दृष्ट्या तु उपकाराय अभवत् इति अहं पश्यामि। अन्यथा तु अहं तु न चिन्तयामि एतावदहं मम रिटैर्मेण्ट् पर्यन्तमपि पाठयितुं न शक्नोमि। मम तावान् व्यस्तकालः तत्र विश्वविद्यालये। चित्तवति नित्यम्। अस्तु, परन्तु एतत् ट्रेण्ड् अहम् इदानीं न त्यजामि। एतत्तु अग्रे अनुवर्तेत। एतदेक उत्तम अवसरः प्राप्तः एतस्य एवं पठितुं। तेन अन्येपि भवन्तः पठितुं शक्नुवन्ति। चित्तवति नित्यं वर्षशब्दान्तात् द्विगोः प्रत्ययस्य नित्यं लुक् स्यात् चेतने प्रत्ययार्थे इति। यत्र चेतन इति यस्य प्राणिविशेषः, यस्य चैतन्यमस्ति, तत् चित्तवति इति। तत्र एवमस्ति, तत्र प्रत्ययार्थः यदि चेतनम् अभिधेयः अस्ति, यस्य चैतन्यमस्ति, प्राणः अस्ति,
द्वितीया समर्थ वर्ष शब्दांत दिगुसप्तक प्रातिपदिकस्य अधीष्टादि अर्थेषु विहितस्य प्रत्ययस्य ख प्रत्ययः वा ठञ् प्रत्ययः तस्य नित्यं लुक् भवति। पूर्वसूत्रे विकल्पेन लुक् आसीत्। यत्र चित्तवती इत्यर्थः भवति चेत् नित्यं लुक् भवति इति उक्तम्। पूर्वसूत्रे वयं पठितवन्तः न, तत्र किं सूत्रं पठितवन्तः इदानीं? वर्षात् लुक् न, वर्षात् लुक् च। तत्र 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 वैकल्पिक लुक् अस्ति, अत्र तु चित्तवती नित्य लुक् अस्ति। तत्र पश्यतु, द्विवर्षो दारकः। किम् उदाहरणं? द्विवर्षो दारकः इति उदाहरणं तत्र अस्ति। तत्र चित्तवती अस्ति। दारकः इत्युक्ते बालकः इत्यर्थः, नवीनः शब्दः। बालकं दृष्ट्वा कोऽयं दारकः इत्यपि प्रष्टुं शक्यते। तर्हि जनाः द्वारं पश्येयुः, एषः द्वारविषये किमपि वदति। दारकः इति अस्ति, दारकः। दारकः इति बालकः इत्यर्थः। तत्र द्विवर्षो दारकः इत्युक्ते 2 वर्षे भूतः बालकः इत्यर्थः। 2 वर्षे भूतः बालकः इत्यर्थः। तत्र किमस्ति? तत्र चित्तवती अस्ति, तत्र बालकः अभिधेयः अस्ति, सः चित्तवान् प्राणिविशेषः। तेन कारणेन तत्र किं भवति? तमधीष्टे भूतो भृतो इत्यादि सूत्रेण तत्र ख प्रत्ययः भवति। तत्र वैकल्पिक लुक् अपि भवति, तम् आसीत्वा अत्र नित्य लुक् भवति। तेन कारणेन द्विवर्ष इति भवति। ठञ् प्रत्ययः वा ख प्रत्ययः तस्य लुक् लोपः। द्विवर्षः दारकः इति प्रयोगः। वर्षात् लुक् च इति उदाहरणं तत्र अस्ति। तत्र अन्यत् किमपि तत्र चित्तवती नित्यम्। षष्ठिकाः षष्ठिरात्रेण पच्यन्ते। षष्ठिकाः षष्ठिरात्रेण पच्यन्ते। बहु उत्तममस्ति। षष्ठिकाः षष्ठिरात्रेण पच्यन्ते इति। षष्ठिरात्रेण पच्यन्ते इत्युक्ते वस्तुतः धान्यादिकं भवति। केषाञ्चन सस्यानां धान्यानां तद् पाकः भवितुं किं भवति? 6 मासाः अपेक्षित न 6 रात्रयः अपेक्षिताः भवन्ति। ते मासद्वये किमपि धान्यानां पाककालः भिन्नः भवति। कस्यचित् एकवर्षं भवति, कस्यचित् मासद्वये भवति, मासत्रये भवति। यदा तादृशं 6 रात्रेण पच्यन्ते इति षष्ठिकाः धान्यविशेषः। तत्र एवमस्ति। तर्हि तत्र सूत्रमस्ति षष्ठिकाः षष्ठिरात्रेण पच्यन्ते इति। पच्यन्ते इत्यर्थे पाकः भवति इति, पकाय जाता है, पाकः भवति इत्यर्थे तस्य इत्यर्थे षष्ठिकशब्दस्य निपातनं क्रियते। अत्र षष्ठिकशब्दस्य निपातनं क्रियते। षष्ठिरात्रेण इत्युक्ते 60 रात्रेण पच्यन्ते इत्यर्थे षष्ठिकः इति शब्दः तत्र निष्पाद्यते। बहुवचनमतन्त्रम् इति उक्तम्। बहुवचनमतन्त्रम् इत्युक्ते तत्र तत्तुसूत्रे तत् तस्य एवं तत्र उद्देशः नास्ति। एवं तद् किं भवति? तदा गौणः अस्ति। अतन्त्रम् इत्युक्ते गौणः इति। तत्र बहु विशेषार्थः तथा किमपि नास्ति। गौणः